हि न व्यतयन्त्येते पुरुषं पुरुषर्षभा समदुःखसुखं धीरं सुमृतत्वाय कल्पते न सतो विद्यते भावो न भावो विद्यते सतः उभयोरपि दृष्टोऽन्तस्त्वनयोस्तत्त्वदर्शिभिः अविनाशी तु तद्विद्धि येन सर्वं इदं ततम् विनाशम् अव्ययस्यास्य न कश्चित्कर्तुमर्हति अन्तवन्त इमे देहा नित्यस्योक्ताः शरीरिणः अनाशिनोऽप्रमेयस्य तस्माद्युज्यस्व भारत ययेनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचिन् नायं भूत्वा भविता वा न भूय अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदाविनाशिनं नित्यम् ययेनम् अजमव्ययम् कथं स पुरुषः पार्था कं घातयति हन्तिकम् वासांसि जीर्णानि यता विहाय न वानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि शम्याति न वानि देहि नैनं चिन्तन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अच्छेद्योऽयं मदाह्योऽयं अक्लेद्यो अशोष्य एव च नित्यः सर्वगतः स्थाणुरचलोऽयं सनातनः अव्यक्तोऽयं अचिन्त्योऽयं अविकार्योऽयमुच्यते तस्माद्येवं विदित्वैनं नानुशोचितुमर्हसि अत चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैनं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युर् ध्रुवं जन्ममृतस्य च तस्मादपरिहार्यर्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तामध्यानि भारत अव्यक्तनिदनानि एव तत्र का परिधेवना आश्चर्यवत्पश्यति कश्चिदेनम् आश्चर्यवद्वदति तथैव चान्या आश्चर्यवच्चैनम् अन्यः शृणोति श्रुत्वापि येनं वेद न चैव कश्चित् देही नित्यम् अवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्मम् अपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्याद्धियुद्धश्रेयोऽन्यत् क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नम् स्वर्गद्वारम् अपावृतम् सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् अत चेत्त्वम् इमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापम् अवाप्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययम् संभावितस्य चाकीर्तिर्मरणाद् अतिरिच्यते
भयाद्रणाद् उपरथम् मम्स्यन्ते त्वां महारतः येषां च त्वां बहुमतो भूत्वा यस्यसि लाघवम् अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहितः निन्दन्तस्तव सामर्थ्यम् ततो दुःखतरम् नु किम् हतो वा प्रपास्यसि स्वर्गम् हतो वा प्राप्यसि स्वर्गम् जित्वा वा भोक्ष्यसे महिम् तस्मादुत्तिष्ठ कौन्तेया युद्धाया कृतनिश्चया सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैनं पापम् अवाप्स्यसि एषा ते अभिहितो सांख्ये बुद्धिर्योगे त्वयि मां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमनासोऽस्ति प्रत्यवायो न विद्यते स्वल्पमपि यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिरेकेहा कुरु नन्दना बहुश्याका हि अनन्तश्च बुद्धयो व्यवसायिनम् यामिमं पुष्पितं वाचं प्रवदन्ति अविपश्चितः वेदवादरतः पार्ता नान्यद् अस्तीति वादिनः कामात्मानः स्वर्गपरा जन्मकर्मफलप्रदं क्रियाविशेषबहुलां भोगैश्वर्यागतिं प्रति भोगैश्वर्यप्रसक्तानां तयापहृतचेतसां व्यवसायात्मिका बुद्धि समादौ न विधीयते त्रैगुण्यविषया वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्तो निर्योगक्षेमात्मवान्।